पञ्चचत्वारिंशः सर्गः अमात्यपुत्रवधः। ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणाम् सुताः निर्ययुर्भवनात् तस्मात् सप्तार्चिवर्चसः महाबलपरीवारा धनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदाम् श्रेष्ठाः परस्परजयैषिणः हेमजालपरिक्षिप्तैः ध्वजवद्विपताकिभिः तोयदस्वननिर्घोषैः वाजियुक्तैर्महारथैः तप्तकाञ्चनचित्राणि चापान्यमितविक्रमाः विस्फारयन्तः संहृष्टाः तटित्वन्त इवाम्बुदाः जनन्यस्तु ततस्तेषाम् विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धव सुहृज्जनाः ते परस्परसङ्घर्षात् तप्तकाञ्चनभूषणाः अभिपेतुर्हनूमन्तम् तोरणे समवस्थितम् सृजन्तो बाणवृष्टिम् ते रथगर्जितनिस्वनाः वृष्टिमन्त इवाम्भोदा विचेरुर्नैऋताम्बुदाः अवकीर्णस्ततस्ताभिः हनुमाञ्चरवृष्टिभिः अभवत्संवृताकारः शैलराडिव वृष्टिभिः सशरान् मोघयामास तेषामाशुचरकपिः रथवेगम् च वीराणाम् विचरन् विमलेऽम्बरे सतैः क्रीडन् धनुष्मद्भिः व्योम्नि वीरप्रकाशते धनुष्मद्भिर्यथा मेघैः मारुतप्रभुरम्बरे सकृत्वा निनदम् घोरम् त्रासयंस्ताम् महाचमूम् चकार हनुमान् वेगम् तेषु रक्षस्सु वीर्यवान् तलेनाभ्यहनत् कांश्चित् पद्भ्याम् कांश्चित् परन्तपः मुष्टिनाभ्यहनत् कांश्चित् नखैः कांश्चित् व्यदारयत् प्रममाथो रसा कांश्चित् ऊरुभ्यामपरान् कपिः केचित्तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत् सर्वम् दिशो दश भयार्दितम् विनेदुर्विस्वरम् नागाः निपेतुर्भुवि वाजिनः भग्ननीड ध्वजच्छत्रैः भूश्चकीर्णा भवद्रथैः स्रवता रुधिरेणाथ स्रवन्त्यो दर्शिताः पथि विविधैश्च स्वरैर्लङ्का ननादविकृतम् तदा सतान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कपिः युयुत्सुरन्यैः पुनरेव राक्षसैः तदेव वीरोऽभिजगामतोरणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे अमात्यपुत्रवधो नाम पञ्चचत्वारिंशः सर्गः।